श्रीमात्रे नमः अष्टादशशक्तिपीठस्तोत्रं लङ्कायां शाङ्करी देवी कामाक्षी काञ्चिकापुरे प्रद्युम्ने शृङ्खला देवी चामुण्डी क्रौञ्चपट्टणे अलम्पुरे जोगुलाम्बा श्रीशैले भ्रमराम्बिका कोल्हापुरे महालक्ष्मी मुहुर्ये ये कवीरा उज्जयिन्यां पीठिकायाम् पुरुहूतिका ओढ्यायां गिरिजादेवी माणिक्या दक्षवाटिके हरिक्षेत्रे कामरूपी प्रयागे माधवेश्वरी ज्वालायां वैष्णवीदेवी गया माङ्गल्यगौरिका स्यां विशालाक्षी काश्मीरेषु सरस्वती अष्टादशसुपीठानि योगिनामपि दुर्लभम् सन्ध्याकाले पठेन्नित्यं सर्वशत्रुविनाशनं सर्वरोगहरं दिव्यं सर्वसम्पत्करं शुभम्